की जय। विश्वक्सेन भगवान की जय। ओम निघ्नेन यज्ञमयजन्त देवानि प्रसमान्यासन् देवाहं महिमानसन्दने यत पूर्वे छात्रासन्ति देवाः। सोपनार्थे क्षेमाय पुनरागमनाय च। विश्वक्सेनः विघ्नेशः सुप्रीतः सुप्रसन्नः वरदो भवन्तु। विश्वक्सेन अनुग्रहकटाक्षसिद्धिरस्तु। संकल्पित आयुष्य होम परिपूर्णता सिद्धिरस्तु। सर्वविघ्न निवारणमस्तु। सर्वकार्येषु विजयप्राप्तिरस्तु। अनिरुद्ध अम्मा पुटिन मामा धूपमाग्रापयामि। ओम दीपं सन्दर्शयामि। ममावसौष्टमश्यमावः जीवनं च दिशो दश। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। After 3 times and remove those stickers, give those apples. அம்மா ஸ்டிக்கர் ரிமூவ் பண்ணுமா பழங்கள்ல। No, don't disturb me. Come here. What is it? Take tulasi and offer. Sticker. मध्ये मध्ये पानीं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। पादप्रक्षालनं समर्पयामि। ताम्बूलं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। पादप्रक्षालनं समर्पयामि। ताम्बूलं समर्पयामि। आफर स्वल्पं நம்ம சில்லறை இங்க இருக்கு। ओम अथो देवावन्तनो यतो विष्टं चक्रमे पृथिव्या सप्तदामभिः इदं विष्टं चक्रमे समूलमशमानं सुरे। पूगीफलश्च कर्पूरे नागवल्लीदलयुक्तं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां। मम मम कुमारस्य पुष्टिका नक्षत्रे जातस्य अनिरुद्धनामधेयस्य आयुर्वृद्ध्यर्थं संकल्पित आयुष्य होमाख्यं श्री सुदर्शन अनुग्रह कटाक्ष सिद्ध्यर्थं ताम्बूलं समर्पयामि। सुवर्णदिव्य मन्त्रपुष्प दक्षिणां समर्पयामि। मङ्गल नीराजनदीपं दर्शयामि। सोदर्शन्युद्धिहान दिश विदिशिरस्कृत्य सा विश्रमस्तिः वाक्यावाक्यान्धकारजगदङ्कारभुना स्वधाम्ना भोक्तर्जोदूरगत्युत्युदरिपोदूकण्ठवैकल्यकन्या ज्वालाजाज्वल्यमाना वितरतु होदां युक्तया भुक्तिदानि। ओम सुदर्शन भगवान की जय। अनया ध्यान आवाहनादि षोडश उपचार पूजया सुदर्शनः सुप्रीतः प्रसन्नः गन्धाः सुगन्धाः सच्चिदापादवचनं पुष्पाणि वचनं स्वामिनः मनस्समाधीयतां समाधिमनसस्मः भवन्तः भवतो बलेन भवतो वीर्येण भवतो भवतो सर्वं करिष्यामि। ओम भगवानेव स्वनीयाम्यस्वरूपं सत्त्वसर्वप्रभावैरस्य आयुष्य होमाख्यं कर्म कर्मणा अखिलबलवर्षान्तं स्वात्मानं समे प्रसङ्गामित्यं। ओम भगवान् पवित्रं ओम वासुदेव पवित्रं ओम तत्पादपवित्रं तत्पादपवित्रं ओम तत्पुण्यां भवन्तो ब्रह्मपुण्यां ओम एकपति द्विपति त्रिपति चतुष्पति षट्पति सेनपत्यसे नमस्ते तुरीयाय दक्षताय पदाय परो रक्षसावदो महाप्रभुतदेशा पराप्रत्येष परं ब्रह्मादिशस्त्रप्रात्माय क्षेत्रविदः सर्वज्ञः सर्वदेशः संस्थशेषास्मा समाराधन्युन्दन्तः सर्वक्रोधान् भगवान् चित्तायस्तो दीर्घायुषं भगवान् आश्रय कृते शिवं पाणिमस्तु शिवं पाणि भगवान् आश्रय कृते सुमनस्समनिस्समस्तु सुमनस्सं भगवान् आश्रय कृते। ओम भगवान वासुदेव वर्ता ओम भगवान संकर्षण वर्ता ओम भगवान प्रद्युम्न वर्ता ओम भगवान नृत्य वर्ता ओम भगवान पुरुष वर्ता ओम भगवान सत्य वर्ता ओम भगवान अच्युत वर्ता ओम भगवान वर्ता ओम भगवान वासुदेवशान्तरस्तो ओम भगवान संकर्षशान्तरस्तो ओम भगवान प्रद्युम्नशान्तरस्तो ओम भगवान नृत्यशान्तरस्तो ओम भगवान पुरुषशान्तरस्तो ओम भगवान अच्युतशान्तरस्तो ओम भगवान नृत्यशान्तरस्तो ओम भगवान वासुदेव प्रीताम ओम भगवान संकृष्ण प्रीताम ओम भगवान प्रद्युम्न प्रीताम ओम भगवान नृत्य प्रीताम ओम भगवान पुरुष प्रीताम ओम भगवान सत्य प्रीताम ओम भगवान अच्युत प्रीताम ओम भगवान प्रीताम शुद्धयेष्टु देव वासुदेव शुद्धये संकर्षण शुद्धयेष्टु प्रद्युम्नश्चाशुद्धये नृत्यकेशश्चाश्रीमन्नारायणस्तदा माधव शुद्धयेजास्तु गोविन्दशुद्धये तदा शुद्धयेष्टस्वाध्या शुद्धये मनुसूदनः त्रिविक्रमः वामनश्चाश्रेधरश्चाशुद्धये ऋषिकेशपत्नाः शुद्धये जगत्पतिः दामोदर शुद्धयेष्टु पुत्रनावशुद्धये त्रिभुवनशुद्धात्मा शुद्धये मनुसूदनः विद्यादिलोकपरस्वरूपशुद्धये लिङ्गमस्तुरोडात्मा शुद्धये बडवाननः धर्मो वागीश्वरदेवः एकानवशस्तदा पारिजातश्चास्तु लोकनाथस्ते दत्तात्रेयस्तदा एकस्तुमजनाश्चास्तु वामनश्चास्तु रामो नृत्यश्चास्तु कृष्णश्चाशुद्धये शुद्धये सदागर्गी सर्वदोक्षैन्द्रः शुद्धये सन्तु सर्वेषां सर्वे सर्वत्र सर्वदा रुद्धये पुष्टये सन्तु शान्तये सुते सदा शिवाय कृतिभ्यां वैद्यनाथकर्मणां मन्त्राणां देशिकेन्द्राणां दासीदासगमापि वेदशास्त्रागमादीनां व्रतानां विष्णुसम्पदाम् आयुष्यारोग्यमेधानां धनधान्यादिसम्पदां राष्ट्रमध्यापि यजमानसम्पदां मध्ये नमः गच्छ वनस्य ॐ तन्मस्मै नमः अज्ञाने पात्रे अग्नोदं शिष्य इन्दने कृत्वार्या. We bought agni from that patra, so we have to do so. Indane pratyalya akapratamana sankramana samutya. Namaskar. Om Brahmagnaye namaha Prangukagne mama Adhumuko bhava. Do like this. Adhumuko bhava, Sumuko bhava, Suprasanno bhava, Varado bhava. Om Ram Sattarishwadaya namaha Om Sutubana Sarve Sava Namaskar. वासुदेवा संकर्षणा प्रद्युम्नमन्त्रे परिस्थीर्य ओम वासुदेवाय नमः ओम संकर्षणाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः। क्षिप्येन्द्रपूर्य नवशित्य प्रणितावत्निधाय ओम कं ब्रह्मणे नमः। ओम कं ब्रह्मणे नमः। इदमासनं त्वं ब्रह्म भव इच्छष्टार्के सम्पूर्णार्चनमस्तु। इच्छष्टार्के सम्पूर्णार्चनमस्तु। आप्याय सुसमेत विस्तस्वमृष्णयम् भवावाजस्य संगते आप्याय स्वसमेत ते विश्वतस्वमृष्णयं भवावाजस्य संगते। वासुदेवाय. You can do here also archana offer garland. Yeah, why? One for the child. I know. One for the child. So before offering child, we have to the Lord. Okay. Okay. This is for the child. Oh, those for anyone. परायणे दुर्वारोस्तुष्मणीः परायणे दुर्वारोस्तुष्मणीः राष्ट्रप्रवेकानि சரியா இருக்கும்.